सुप्रसन्नं गुरुत्तमं प्रणम्य शिरसा भक्त्या प्रपृच्छं प्रश्नमुत्तमम् ओ देव सर्वदेवानामुत्तमः परमप्रियः यन्नामस्मरणादेवामुच्यते सर्वकिल्बिषैः इति पृष्टः प्रसन्नात्मा एकान्ते ज्ञाननिष्ठितः तत्क्षणालब्धचैतन्यो निर्मलः
कालसृष्टिरिविदिग्धन्तः विश्वरूप इति ध्यानम् श्रीमेर्देव प्रसादसिद्ध्यर्थे पारायणे विनियोगः। ॐ नमो भगवते मेर्देवाय इति मूलमन्त्रेण न्यासः ध्यानम् हृदयकमलमध्ये निर्विशेषं निरीहम् हरिहरविधिवेद्यं योगिविद्यानगम्यं जननमरणभीतिभ्रंसित्सत्सिस्वरूपं सकलभुवनबीजं श्रीमेर्चैतन्यमीडे सकलभुवनबीजं श्रीमेर्चैतन्यमीडे सकलभुवनबीजं श्रीमेर्चैतन्यमीडे व्याघ्राजिनासनासीनं दरस्मेरमुहाम्बुजं चिन्मुद्रधारिणं वन्दे मेहरवतारपूरुषं पुराणपुरुषं परमं पवित्रं युगावतारं त्रैलोक्यनाथं सत्यं शिवं सुन्दरं दिव्यरूपं मेहेर्देवं शरणं प्रपद्ये। एवं ज्ञात्वा गुरुं नत्वा मानसे पूजयेत् ततः स्तोत्रमेतत् पठे नित्यं श्रद्धाभक्तिसमन्वितः। ॐ अवतार श्रीमेहेर्बाबा अनन्तज्ञानसागरः आदिदेवो महादेवः स्वयंभूर्परमानजः आनन्दभक्तनश्चानन्दादिशक्तिरयो निजः आद्यश्चाद्यत्रयोऽन्यात्मा मौनिरासिकवत्सलः नारायणः परो व्यक्तो व्यक्ताव्यक्तः सदाशिवः परात् परः परब्रह्मा परमात्मा सनातनः ब्रह्मा विष्णुश्च रुद्रश्च सूर्यसोमो यमापतिः विश्वकर्ता विराट् रूपो विश्वेशो विश्वभावनः वेदान्ततत्त्वज्ञो वेदान्तार्थप्रबोधकः चिन्मुद्रधारी चिन्मौनिर्दक्षिणामूर्तिरूपधृत् सनकादिसमाराध्यः सच्चिदानन्दविग्रहः योगो योगिजनप्रीतो योगीशो योगवित्तमः नित्यशुद्धो नित्यबुद्धो निर्विकल्पो निरञ्जनः निर्ममो निरहङ्कारो निर्द्वन्द्वो निरपेक्षकः सर्वस्वरूपः सर्वज्ञः सर्वव्यापी महेश्वरः दशावतारी दाशार्हो दशावस्तो दशोद्भगः रामः कृष्णो जुरागस्त्रो बुद्धः क्रिस्तोर्महम्मदः मौनभाषी मौनमूर्ति मौनी सहसी मेहेर्ब्रह्म
प्रियतमः प्रेमा प्रेमिकः प्रेमसागरः कारुण्यमूर्तिः कारुण्यः करुणावाङ्गवीक्षणः कमनीयः कप्रभागः कान्तः कमललोचनः शङ्करः श्रीकरः श्रीसहसिंहुस्तम्भः प्रजापतिः गुह्यो गरीरो गहनो गुप्तज्ञानप्रबोधकः विष्णुब्रह्मादिवन्द्यश्च व्यक्तब्रह्मविलक्षणः विमुक्तो विमलः शुद्धो विश्वात्मा विश्वमानसः अच्युतो नन्दो गोविन्दो गोविदात्मतिरव्ययः आधारशक्तिरचलश्चानन्तज्ञानभास्करः अमूर्तिरनलोचिन्त्यः सत्यमद्भुतविग्रहः सर्वदेवमयो ब्रह्मा गुरुर्वागीश्वरः पतिः श्रीनिवान् परमानन्दः शरीराद्रियनन्दनः भावाजानुप्रबुद्धश्च सायीनाथसुसन्नुतः नारायणगुरुप्रीता उपासनि समास्थितः ताजुद्दीनुप्रपन्नश्च मौनिरान् मुनिसेवितः विश्वहेतुर्विश्वतृप्तः सर्वोत्कृष्टः सतां प्रियः अध्यात्मविद्या विद्यात्मा विशुद्धात्मा विमोचनः उद्धारणो विशालाक्षा उद्भवस्थितिकारणः ऊर्ध्वगः सत्तदाचारा उत्तमोत्तमजीवनः नरो नारायणो विष्णुर्नागेशो निगमाश्रयः नादमिन्दुकलानीतो नामरूपविवर्जितः नामपारायणं प्रीतो नादब्रह्मनरेश्वरः सहस्रनामा सर्वेशः सर्वलोकमहेश्वरः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्यानप्रबोधकः चतुरात्मा चतुर्भागश्चतुर्मार्गश्चतुर्मुखः त्रयम्बकाश्रमवासी च व्याघ्रारण्यगुहाश्रयः दिव्यजीवनसम्पन्नो नव्यजीवनसंयुतः प्रेमोन्मत्तसमुद्धता भिक्षुदानतत्परः शरणागतदीनार्ता परित्राणपरायणः स्वयं प्रभुरनिर्वेद्य स्वप्रकाशचिरन्तनः कलिदोषनिराकर्ता प्रधानपुरुषेश्वरः सत्यवाक् सत्यवादी च सत्यमूर्तिः सतां गतिः सन्मार्गः सत्यसन्धः सद्गुरुः साधुपूजितः सर्वेश्वरः सर्वमयः सद्भूतिः सत्परायणः सर्वगतः सत्यः सर्वकारणकारणः सुवर्णवर्णस्वर्णाङ्गो दिव्याङ्गो दिव्यदर्शनः एकान्तवासी संसेव्य सर्वदर्शनतत्परः कारागृहविमोक्ता च सदा शत्रुघ्नसेवितः योगक्षेमरतः शान्तो भक्तवृन्दपरिवृतः प्रपन्नातिहरो भारी हैमकेशो हरो हरिः सुप्रसन्नो मृदु
विश्वो वैश्वानरः कालो विश्वरूपो विराट्पतिः विश्वविज्ञानसम्पन्नो विश्वरूपप्रदर्शकः अन्तर्याम्यन्तरारामा आत्मा रामो यनन्तचित् प्रसन्नवदना भोजः पुल्लपद्मविलोचनः आत्मयोनिः स्वयं जातो बोधभव्यभवोद्भवः प्रणवः प्रणवाधारः प्राणे सह प्राणदायकः ईश्वरस्थाणुरीशानः सहस्रांशः सहस्रपात् सहस्रमूर्धा सर्वात्मा सर्वलोकिशिरोमुखः वरीयान्वदतो मन्यो विद्वान् विश्वामरेश्वरः गम्भीरो गगनान्तस्थो विनिर्वान् मेघवाहनः सर्ववेदान्तसंवेद्यः सद्रूपः सदसद्गुरुः ज्ञानगम्यो दृढप्रज्ञस्त्रिकालज्ञस्त्रिलोचनः क्षेत्रप्रदः क्षेत्रवासः क्षेमकृत्क्षेत्रपालकः गोष्पदक्षेत्रनिलयः क्षेत्रज्ञोऽक्षरपूरुषः देशदेशान्तसञ्चारी प्राक्पश्चिमसमन्वयः आन्ध्रदेशानुरागी च माण्डव्याश्रमसङ्गमः अनादिमध्यनिधनो ह्यात्मबोधः प्रियं वदः अजातशत्रुरालोकः सम्भाव्यः सर्वपूरकः ब्रह्मसृष्टिस्वसुत्सर्गः सर्गस्थितिलयात्मकः सन्निवासः सहस्रांशः सर्वदः सर्वगोचरः उत्तमोपदेवो प्रागुप्तविद्यागुहाश्रयः भक्तिगम्यो ज्ञानगम्यो मोक्षगम्यो जगद्गुरुः वसुप्रदो वासुदेवो वाचस्पतिरुदारधीः विद्याराजो ज्ञानराजो ज्ञानसिन्धुरकण्डलीः अलङ्करिष्णुरचलो रोचिष्णुर्विष्करस्रवाः आधारः सकलाधारो निराधारो निरामयः युगरूपो युगाध्यक्षो युगकृद्युगवासकः युगप्रवर्तको युग्मो त्रियुगो त्रिदशेश्वरः भूतिर्विभूतिसम्भूतिर्भूतात्मा भूतभावनः भूर्भुवस्वः सप्तलोकः सप्तास्वः सप्तभूमिकः गायत्री वल्लभो भर्गो वरेण्यः सविता रविः पञ्चाक्षरः पञ्चकृत्यः पञ्चब्रह्मासनस्थितः अनिर्देशवपुः श्रीमानवाङ्मानसगोचरः अनिरुद्धो प्रतिद्वन्द्वा आत्मवानात्मगोचरः अभिरामसुकर्मण्यः सुशरण्यसुलक्षणः सुमुखः सुप्रसन्नश्च सुपर्णस्तु सुदर्शनः
स्वयं सिद्धादितपदाम्बुजः दामोदरो ऋषिकेशः केशवो माधवस्वभूः अव्यक्तमूर्तिरमवः पावनो बुधमूर्तिमान् ज्ञानदो जगदानन्दो जगदादिजनार्दनः ओङ्कारवाच ओङ्कार ओजस्वानोषधीपतिः ॐ तत्त्वबोधकस्तत्त्वज्ञेयस्तत्त्वनिरूपकः निष्कलो निर्मलो नित्यो नित्यानित्यो निराश्रयः निर्द्वन्द्वो नित्यसत्त्वस्थो निराभासो निरन्तकः निःश्रेयसो निरातङ्को निरवज्यो निराकुलः निर्वैरो निरहङ्कारो निर्ममो निरसूयकः संसारवैद्य सर्वज्ञः सर्वदेशजवेशजः सृष्टिस्थितिलयक्रीडस्वसंवेद्य सदक्षिणः कालस्वरूपः कालज्ञः कालचक्रप्रवर्तकः कालयन्ता कालभोक्ता कालातीतः कलानिधिः जटावान् कर्णशालास्ता श्रीघनो दुष्टमोहनः दाता विधाता सन्दाता ज्ञाता ज्ञेयः समो समः सदसद्व्यक्तो विव्यक्तः सचेतनरचेतनः आदिकर्ता सर्वसत्यः सर्वयोगविनिःसृतः ज्ञानविज्ञानानन्दो बोधः संवित्समोमयः गतिर्भक्ता प्रभुः साक्षी पिता माता पितामहः अनन्तविद्या प्रभवो मूला विद्या विनाशकः आदिविद्वान् वेदकर्ता वेदात्मा श्रुतिसागरः श्रीवल्लभः शिवारम्भः शिवस्कन्दः शिवप्रियः धर्मशास्ता धर्मरूपो धर्मज्ञो दम्भवज्जितः गुणवान् च गुणातीतो गुणभृद्गुणभासकः गुणप्रियो गुणोपेतो गुणगण्यो गुणाकरः पर्वतिगात् परं ब्रह्मा प्रथमात्मा परं तपः जगत्क्षेमं कृतो नित्यः कृपालुः सज्जनाश्रयः परेशः परमाकाशः परं ज्योतिः परागतिः परं पदं परं नाम परमेष्टि परो रजः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्माण्डान्तर्बहिस्थितः ब्रह्माण्डगर्भो ब्रह्माण्डो ब्रह्मिष्ठो ब्रह्मबोधितः देवताङ्गो देवदेवो देवेशो देवताग्रजः अग्राह्य सर्वजित्येकः समर्थो दत्तनाशनः कौसल्यातनयो रामो राघवो भरताग्रजः जानकी परिणीता च सदा मनुमता स्थितः देवकी गर्भसम्भूतो वासुदेवो यदोक्षजः प्रद्युम्न जनका कृष्णो रुक्मिणी सत्यवल्लभः सूर्यसोमेक्षणो विश्वरूपो विश्वस्य भारगः सर्वसंशयविच्छेदा निर्वाणसुपदायकः निर्विको निःस्पृहो सङ्गो निर्भयो नीतिमार्गः
स्थिरयोग स्थिराधार स्थिरमार्ग स्थिरोगमः मनुजो मानवातीतो मानवेन्द्रो महोदयः महनीयो महातेजो मोक्षसंदायको बलः महानन्दो महाज्ञानी महाशान्तो महागुणः महानहियान्दैवो महियान्महिमोज्ज्वलः महायोगी महाधीरो महादेवो महाप्रभुः महावीरो महाबाहुर्महाधर्मो महामहः कारुण्यसागरः कान्ताकारणं करणं कृतिः सुब्रह्मण्य सुप्रवेशस्तारुमाससुवाननः ॐ श्रीं वेङ्कटेश्वरबाबा मिहिरश्चिमिरान्तकः लोकबन्धुर्लोकनाथसहस्रांशुर्महाद्युतिः अमृतांशोऽमृतवर्णनीयात्मा महातपाः सुप्रसादः प्रसन्नात्मा गुरुप्रासादसंस्थितः विशिखरो रोहितो रोचेर्विशिष्टशिष्टपूजितः विश्वयो निर्विश्वनाथो विश्वजेयो विशाम्पतिः तेजो वृषो ऋषिकेशो वेदपुञ्जो वृषाकृतिः प्रणवो विभवो जयश्यामरमः पुमान् परद्दिनि परमस्रष्टा प्रकाशात्मा प्रतापनः अनिर्विण्णो प्रतिरजो यद्वयं ब्रह्मतारकः सत्यवद सत्यपर सत्यसन्धः सतां गतिः सत्यवाक् सत्यसङ्कल्पः स्वतन्त्रः सत्यजीवनः अन्तश्चरो यन्तरात्मा प्रत्यगात्मा चिदात्मकः रोचनो रोचमानश्च लोकज्ञो रुजनासकः वर्चस्वी दानशीलश्च तेजस्वी तेजसान्पतिः हिरण्मयस्तत्पुरुषो हिरण्याद्रिहिरण्यतः कर्ता कर्ता विकर्ता च स्तुतिस्तोत्रास्तवः प्रियः सर्वप्रकृष्टसर्वेष्टो हर्षशोकाजनाकुलः भक्तप्रियो मुक्तिदाता शक्तिदः शक्तिवर्धनः प्रेमदासः प्रेमवस्य प्रेमिकाभीष्टदायकः आयुप्रदो महायुष्मान् विश्वस्राव्योर्धनन्दरः अतिदिव्यमहामूर्ति भगवत्प्रेमवर्धनः महाविचारकत्वं श्रीमन्त्रतन्त्रविमोचनः वन्ये वर्णाश्रमातीतो वेदवेदान्तनिष्ठितः श्रीदत्तसद्गुरो नाथो गायत्री मन्त्रभावितः अगस्त्यस्तुतिसन्तुष्टो दर्शिता व्यक्तभावनः धन्वन्तरि धर्मतेजा धर्मद्रष्टा किलादिकृत्
चिच्चिक्ति चिन्मयस्ताता चिदचिच्चिदात्मकः चिदालोकश्चिदाभासश्चिदानन्दश्चिदाश्रयः अणोरणीयामतो महियाम्यभिमानसि इलाहीयजदानल्ला आशे आलाहाभिस्त्रियः सना सनातनमः सत्यप्रेम प्रबोधकः सप्तशक्तिः सप्तनामा सप्तैदा सप्तभूमिकः षट्पञ्चसिद्धसंसेव्यः सप्तावरणसंयुतः विंशोत्तरशतानीकः सप्तसाहस्रमण्डलः पूजिताखिलदेवीसो विश्वादैकावतारकृत् अमरो नित्यमुक्तात्मा भक्तचिन्तामणिः सदा ब्रह्मतेजोमयो ब्रह्म श्रीमयश्च त्रयीमयः अचिन्त्यात्मविस्तारो विश्ववृक्षो विराट् स्वराट् ब्रह्मविद्या भोगिरूपो ब्रह्मज्येष्ठसुचिस्रवाः त्रीनादैकशरण्यो विश्वैकव्यसनामहः अनन्तमन्त्रकोटिशः सप्तब्रह्मैकपावनः समस्तपादकध्वंसी सिद्धमन्त्रादिकामयः रम्यमायो विश्वविश्वो रमणो रमणप्रियः समस्तदेवतामूर्तिः सर्वदैवतपूजितः वैकुण्ठोऽनन्तमाव्यात्मा सीमानोचितशासनः व्यापी व्याप्यः कृपाकर्ता कृतज्ञसज्जनावनः सकलावरणो मेघः सर्वदेव सुरार्चितः स्वर्गत्रविश्चेति स्वात्मसाम्राज्यदायकः ज्ञानसिन्धुर्दया सिन्धु क्षमा सिन्धुर्जगत्पिता जगद्विद्वेषी सुगमो ब्रह्मानन्दं बृहत् सर्वव्यापी सदा गतिः समात्मा संवितः साध्यः सारण्यः सर्वदर्शनः नित्यस्वस्थाश्रय सर्वभद्रग्राह्ये सुमैकधृत् अमृच्छुरमृतो धाम गुरो गुरुतमोद्वयः विभुर्विस्मृतोऽप्यर्थो हि श्रीकीर्ति स्वयं धृतिः कोटिसूर्यप्रदीपासो वायुकोटिमहाबलः समुद्रकोटिगम्भीरस्फीतकोटिसमाह्वयः यदा योग्याखिलकृपः सर्वसूर्योऽखिलेष्टदः आत्मतत्त्वादिमहत्तृश्रेष्ठसत्यप्रवर्तकः जगत्सेतुर्धर्मसेतुर्धीरोरिष्टधुरन्धरः ब्रह्मबोधमपरानन्दो यज्ञात्मस्वरूपवान् कविर्जगद्रुपद्रष्टा दृढलौकिकविग्रहः प्रपन्नपालनो काले ब्रह्मज्ञो ब्रह्मवर्धनः आत्मप्रकाशापूर्णश्री आदिनारायणेक्षितः सर्वावताराधिष्ठाता महीमङ्गलदायकः स्वभावशुद्धसन्मित्रसच्चिदानन्दलक्षणः पञ्चब्रह्मसमुत्पत्तिर्विश्वेशो विमलोदयः सदा नवः सदा भद्रः सदा शान्तः सदोचितः सदा प्रियः सदा पूज्यः सदा पूर्वः सदा गुरुः पीयूषः सर्वरोगज्ञः सर्वदुर्गः सौम्यकृत् समस्त
सदेव कवचं सर्वदेव शिरोमणिः व्याघ्राजिनासनासीन सर्वदेव नमस्कृतः पूजा पूजन पूज्यश्च पूर्णमूर्तिः पुरातनः नराकृति पूर्णब्रह्मा नारायण परायणः महीपीठमहाध्यक्षो महाराजो महागुरुः अनन्तवक्रो अनन्ताङ्गो अनन्तरूपो अनन्तकृत् अनन्तशक्तिबाहुरो अनन्ताङ्घ्रिरनन्तदृक् अनन्तदेवता सेव्यो अनन्तसुखदायकः अनन्तनामा अनन्तश्री अनन्ताय नमो नमः सन्नद्धः कवची भट्टी चक्री चक्री गदाधरः वनमाली शारङ्गरन्वी नन्दकी गरुडध्वजः श्रीगरुडध्वजो नमः सर्वायुधधर शारङ्गी चक्री चक्री जनन्दकी अवतारी मही विष्णुर्विहृद्देवो विरक्षतु श्रीविहृद्देवो विरक्षत्वो नमः सर्वायुधधर शारङ्गी चक्री चक्री जनन्दकी अवतारी मही विष्णुर्विहृद्देवो विरक्षतु श्रीविहृद्देवो विरक्षत्वो नमः सर्वायुधधर शारङ्गी चक्री चक्री जनन्दकी अवतारी मही विष्णुर्विहृद्देवो विरक्षतु श्रीविहृद्देवो विरक्षत्वो नमः इति श्रीमन्निर्भावानामसाहस्रमुत्तमम् कीर्तनीयमिदं स्तोत्रं नित्यं भक्तिसमन्वितः श्रीचैतन्यगुरो प्रोक्तं निहिर्नामसहस्रकम् सर्वापराधशमनं परं भक्तिविवर्धनम् अक्षयब्रह्मलोकादि सर्वार्थस्यैकसाधनम् समस्तसुखदं सत्यं परं निर्वाणदायकम् कामक्रोधादिनिःशेष सर्वसंस्कारशोधनम् सर्वप्रेमिकलोकानां सर्वाभीष्टफलप्रदम् अप्रज्ञायशमनं ज्ञानविज्ञानदायकम् सर्वैश्वर्यप्रदं सर्वसिद्धिदं सर्व
సద్గురు శ్రీ మేఘ చైతన్య జీ